निष्ठितो विजयते गोपालचूडामणिः स्तोत्रम्। ॐ क्लीं देवः कामदेवः कामबीजशिरोमणिः श्रीगोपालो महीपालः सर्ववेदाङ्गपारगः धरणीपालको धन्यः पुण्डरीकः सनातनः गोपतिर्भूपतिः शास्ता प्रहर्ता विश्वतोमुखः आदिकर्ता महाकर्ता महाकालः प्रतापवान् जगज्जीवो जगद्धाता जगद्भर्ता जगद्वसुः मत्स्यो भीमः कुहूभर्ता हर्ता वाराहमूर्तिमान् नारायणो हृषीकेशो गोविन्दो गरुडध्वजः गोकुलेन्द्रो महाचन्द्रः शर्वरी प्रियकारकः कमलामुखलोलाक्ष पुण्डरीकशुभावः दुर्वासाः कपिलो भौमः सिन्धुसारङ्गसङ्गमः गोविन्दो गोपतिर्गोत्रः कालिन्दी प्रेमपूर्वकः गोपस्वामी गोकुलेन्द्रो गोवर्धनवरप्रदः नन्दादिगोकुलत्राता दाता दारिद्र्यभञ्जनः सर्वमङ्गलदाता च सर्वकामप्रदायकः आदिकर्ता महीभर्ता सर्वसागरसिन्धुजः गजगामी गजोद्धारी कामी कामकलानिधिः कलङ्करहितश्चन्द्रो बिम्बास्यो बिम्बसत्तमः मालाकारः कृपाकारः कोकिलास्वरभूषणः रामो नीलाम्बरो देवो हले दुर्दममर्दनः सहस्राक्षपुरीभेत्ता महामारी विनाशनः शिवः शिवतमो भेत्ता बालारातिप्रपूजकः कुमारी वरदायी च वरिण्यो मीनकेतनः नरो नारायणो धीरो राधापतिरुदारधीः श्रीपतिः श्रीनिधिः श्रीमान् मापतिः प्रतिराजः वृन्दापतिः कुलग्रामी धामी ब्रह्म सनातनः रेवतीरमणो रामश्चञ्चलश्चारुलोचनः रामायण शरीरोऽयं रामी रामः श्रियःपतिः शर्वरः शर्वरी शर्वः सर्वत्र शुभदायकः राधाराधितो राधी राधा चित्तप्रमोदकः राधारतिसुखोपेतो राधामोहन तत्परः राधावशीकरो राधा हृदयाम्भोज षट्पदः राधालिङ्गन सम्मोहो राधानर्तन कौतुकः राधा संजात सम्प्रीति राधा काम फलप्रदः वृन्दापतिः कोशनिधि कोकशोक विनाशकः चन्द्रापतिश्चन्द्रपतिश्चण्डकोदण्डभञ्जनः रामो दाशरथी रामो भृगुवंश समुद्भवः आत्मा रामो जितक्रोधो मोहो मोहान्धभञ्जनः वृषभानुर्भवो भावः काश्यपिः करुणानिधिः कोलाहलो हलिहाली हेलिहलधर प्रियः राधामुखाब्ज मार्तण्डो भास्करो रविजो विदुः विधिर्विधाता वरुणो वारुणो वरुणि प्रियः रोहिणी हृदयानन्दी वसुदेवात्मजो बली नीलाम्बरो रोहिणेयो जरासन्धवधूमलः नागो नवाम्भो विरुदो वीरः वरदो बली गोपथो विजयी विद्वान् शिपविष्टः सनातनः परशुरामवचोग्राही वरग्राही श्रृगालः दमघोषोपदेष्टा च रथग्राही सुदर्शनः वीरपत्नीय शस्त्राता जराव्याधिविघातकः द्वारकावास तत्त्वज्ञो हुताशनवरप्रदः यमुना वेगसंहारी नीलाम्बरधरः प्रभुः विभूषरासनो धन्वी गणेशो गणनायक सीतानन्दकरो रामो वीरो वारिधिबन्धनः खरदूषण संहारी साकेत पुरवासनः चन्द्रावलीपतिः कूलः केशी कंसवधो